ಶಿವಸಹಸ್ರನಾಮ ಸ್ತೋತ್ರವನ್ನು ಕಲಿತಾ ಇದ್ದೀವಿ ಈಗ ನೂರ ಐವತ್ತು ಶ್ಲೋಕಗಳನ್ನು ಮುಗಿಸಿದ್ದೀವಿ ಈಗ ಮುಂದಿನ ಶ್ಲೋಕವನ್ನು ಕಲಿತಾ ಹೋಗೋಣಂತೆ ನೂರ ಐವತ್ತ ಒಂದನೇ ಶ್ಲೋಕ ಹೇಗಿದೆ ಅಂದರೆ ಅಭಿರಾಮಸ್ಸುರಗಣೋ ಅಭಿರಾಮಸ್ಸುರಗಣೋ ವಿರಾಮ ಸರ್ವ ಸಾಧನಃ विराम सर्वसाधनः ललाटाक्षो विश्वदेवो ललाटाक्षो विश्वदेवो हरिणो ब्रह्म वर्चसः हरिणो ब्रह्म वर्चसः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः नियमेन्द्रियवर्धनः सिद्धार्थसिद्धभूतार्थो ಸಿದ್ಧಾರ್ಥ ಭೂತಾರ್ಥೋ ಅಚಿಂತ್ಯ ಸರ್ವವ್ರತ ಶುಚಿಹಿ ಇಲ್ಲಿ ಭೂತಾರ್ಥೋ ಚಿಂತ್ಯ ಅಂತ ನಿಲ್ಲಿಸದೆ ತೊಗೊಂಡ್ರೆ ಸಿಂಗಲ್ ಲೈನಲ್ಲಿ ಹೇಳಬೇಕು ಅನಿಷ್ಟಗೆ ನಿಲ್ಲಿಸಬೇಕು ಅಂದರೆ ಸಿದ್ಧಭೂತಾರ್ಥ ಅಂತ ತಗೊಂಡು ಅಲ್ಲಿ ಅಕಾರ ಇದೆ ಅಚಿಂತ್ಯ ಸರ್ವವ್ರತ ಶುಚಿ ಅಂತ ಹೇಳಬೇಕು ಸ್ಥಾವರಾಣಪತಿಯಮೇಂದ್ರಿಯವರ್ಧನ ಸಿದ್ಧಾರ್ಥ ಸಿದ್ಧ ಭೂತಾರ್ಥ ಇಲ್ಲ ಭೂತಾರ್ಥೋ ಕೂಡ ಹೇಳ್ಬೋದು ಅಚಿತ್ಯ ಸರ್ವ್ರತ ಶುಚಿ ವ್ರತಿಪ ಪರಂ ಬ್ರಹ್ಮ ವ್ರತಿಪ ಪರಂ ಬ್ರಹ್ಮ ಭಕ್ತ ಪರಮಗತಿ भक्तानां परमागतिः विमुक्तो मुक्ततेजश्च विमुक्तो मुक्ततेजश्च श्रीमान् श्रीवर्धनो जगत् श्रीमान् श्रीवर्धनो जगत् व्रताधिपः परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजश्च श्रीमान् श्रीवर्धनो जगत् इल्गे सहस्रनाम मुग्यते मे फलश्रुति इत्यादि मुन्दे यथा प्रदानं भगवान् यथा प्रदानं भगवान् इति भक्त्यास्तुतोमया इति भक्त्यास्तुतोमया इ ಈ ರೀತಿಯಾಗಿ ಸಹಸ್ರನಾಮ ಹೇಳಲಾಯಿತು ಅಂತ ಇಲ್ಲಿ ಮತ್ತು ಭಗವಾನ್ ಅಂತ ಅನುಷ್ಠುಪ್ಗೆ ತಗೊಂಡು ಇತಿಭಕ್ತಿಯ ಸ್ತುತೋ ಮಯ ಅಂತ ಹೇಳಬೇಕಾಗತ್ತೆ ಇಲ್ಲಿ ಮಯಾನ್ ಅಂತ ಕೂಡ ತಗೋಬೋದು ಇಲ್ಲಿ ಅನ್ನ ಬ್ರಹ್ಮಾದಯೋ ಅಂತ ಬರುತ್ತೆ ಅನ್ನ ಬ್ರಹ್ಮಾದಯೋ ದೇವ ಅನ್ನ ಬ್ರಹ್ಮಾದಯೋ ದೇವ विदुस्तत्त्वेन नर्षयः विदुस्तत्वेन नर्षयः स्तोतव्यमर्च्यं वन्द्यं च स्तोतव्यमर्च्यं वन्द्यं च कस्तोष्यति जगत्पतिं कस्तोष्यति जगत्पतिं यन्नब्रह्मादयो देव विदुस्तत्वेन नर्षयः स्तोतव्यमर्च्यं वन्द्यं च कस्तोच्यति जगत्पतिं भक्तिं त्वेवं पुरस्कृत्य भक्तिं त्वेवं पुरस्कृत्य मया यज्ञपतिर्विभुः मया यज्ञपतिर्विभुः ततोऽभ्यनुज्ञां सम्प्राप्य ततोऽभ्यनुज्ञां संप्राप्य स्तुतो स्तुतोमतिमतां वरः मतिमतां वरः भक्तिं त्वेवं पुरस्कृत्य मया यज्ञपतिर्विभुः ततोऽभ्यनुज्ञां सम्प्राप्य स्तुतोमतिमतां वरः शिव मेभिः स्तुवं देवं शिव मेभिः स्तुवं देवं नामभिः पुष्टिवर्धनैः नामभिः पुष्टिवर्धनैः नित्ययुक्तशुचिर्भक्तः नित्ययुक्तशुचिर्भक्तः प्राप्नोत्यात्मानमात्मना प्राप्नोत्यात्मानमात्मना शिवमेभिः स्तुवं देवं नामभिः पुष्टिवर्धनैः नित्ययुक्तः शुचिर्भक्तः प्राप्नोत्यात्मानमात्मना एतद्धि परमं ब्रह्मा परं ब्रह्मादि एतद्धि परमं ब्रह्मा परं ऋषयश्चैव देवाश्च ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्परं स्तुवन्त्येतेन तत्परं ये, ये, ये तद्धि परमं ब्रह्म ब्रह्मादिगच्छति ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्परं स्तूयमानो महादेवः तुष्यते नियतात्मभिः स्तूयमानो महादेवः तुष्यते नियतात्मभिः भक्तानुकम्पी भगवान् भक्तानुकम्पी भगवान् आत्मसंस्ताकरो विभुः आत्मसंस्थाकरो विभुः स्तूयमानो महादेवः तुष्यते नियतात्मभिः भक्तानुकम्पी भगवान् आत्मसंस्थाकरो विभुः तथैव च मनुष्येषु तथैव च मनुष्येषु ये मनुष्यः प्रधानतः ये मनुष्यः प्रधानतः आस्तिकाश्रद्ददानाश्च आस्ति आस्तिकश्रद्ददानश्च बहुभिर्जन्मभिस्तवैः बहु बहुभिर्जन्मभिस्तवैः तथैव च मनुष्येषु ये मनुष्यः प्रधानतः आस्तिकश्रद्ददानश्च बहुभिर्जन्मभिस्तवैः